जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। 14तमः श्लोकः। अधिष्ठानं तथा कर्ता करणञ्च पृथग्विधं विविधा च पृथक्चेष्टा दैवञ्च एव अत्र पंचमम्। ओम। गीताचार्यः श्रीकृष्ण परमात्मा सार्जुनम् अस्मान् सर्वान् मोक्षसंन्यासयोगं शिक्षयति। परमात्मा वदति, अर्जुन, कर्मणां सिद्धये पञ्चकारणानि भवन्ति इति मया पूर्वोक्तम्। ते प्रथमः शरीरं, द्वितीयः शरीरस्थ आत्मा, तृतीयः विविध इन्द्रियाणि, चतुर्थः विविधचेष्टाः उत प्राणवायुवादि शरीरस्थचेष्टाः, तथा पञ्चमः दैवम् उत परमात्मा। एवं श्रीकृष्ण परमात्मा अत्र वर्णयति यत् शरीरं, शरीरस्थ आत्मा, पञ्चकर्मेन्द्रियाणि तथा पञ्चज्ञानेन्द्रियाणि, प्राण, अपान, उदान, समान, व्यानादि पञ्चवायुः, तथा स्वयं दैवम् उत सर्वभूतस्थ परमात्मा। एतानि पञ्चकारणानि सर्वकर्मणां कारणानि भवन्ति। अतः सर्वाणि अपि कर्माणि श्रीमन्नारायणोक्तपञ्चकारणैः एव भवन्ति इति स्मरामः। अपि च प्रधानकारणं स्वयं श्रीकृष्णपरमात्मा एव भवति इति अवगच्छामः। अतः सर्वाणि कर्माणि श्रीमन्नारायणे कृतसेवा इति कुर्मः। श्रीमन्नारायणप्राप्तिः एव जीवलक्ष्यम् इति मत्वा श्रीमन्नारायणे एव शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। अधिष्ठानं तथा कर्ता करणञ्च पृथग्विधं विविधा च पृथक्चेष्टाः दैवं चैवात्र पंचमम्। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा, तपः, यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् 8 प्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता
अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। अधिष्ठानं तथा कर्ता करणञ्च पृथक्विधं विविधा च पृथक् चेष्टा दैवञ्च एव अत्र पञ्चमम्। ॐ अधिष्ठानं तथा कर्ता करणञ्च पृथक्विधं विविधा च पृथक् चेष्टाः दैवञ्चैवात्र पञ्चमम्।